ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतो रणम् उपागम्य अविद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति अवस्थिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः लो वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खगस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधी रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मान् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वह्नये
सूर्याय लोकसाक्षिणे नासायत्येष वैभूतं तथैव सृजति प्रभुः जायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च क्रतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्यातु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिः भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागम सर्वयत्नेन महतावधे तस्य द्रुतोऽभवत् अधरविभद निरीक्ष्य रामं मुदितमानः परमं हृषमाणः निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महासूरं ब्रह्म विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् बृंहितं तेजःपुञ्जं च वायुराकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसङ्कासं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं महातेजः प्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्
आमिषं मधुपानं च यः करोति रवेर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्दिने नव्याधि शोकदारिद्र्यं सूर्यलोकं स गच्छति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतो रणम् उपागम्य भविद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पातिहवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खगस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्राक्षी सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधी रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मान् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः
नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नासाय क्लेश वैभूतं तथैव सृजति प्रभुः गायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु प्रविप्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्यातु परं हर्षमवाप्तनवान् त्रिराचम्य शुचित् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागम सर्वयत्नेन महतावधे तस्य द्रुतोऽभवत् अधरविवदनिरीक्ष्य रामं मुदितमानः परमं प्रहृषमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं
सूर्यं जगत्कर्तारम् महातेज प्रदीपनम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रवेर्दिने सप्तजन्म भवेद् रोगी जन्म जन्म दरिद्रता स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्दिने नव्याधि शोकदारिद्र्यं सूर्यलोकं स गच्छति ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यमक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पातिहवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः लो वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खभस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधी रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा
नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नासाय क्लेश वैभूतं तथैव सृजति प्रभुः गायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य च त्यातु परं हर्षमवाप्तनवान् त्रिराचम्य शुचित् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत्नेन महतावधे तस्य द्रुतोऽभवत् अधरविवद निरीक्ष्य रामं मुदितमानः परमं प्रहृषमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्
रावणं चाग्रतो दुष्ट्या युद्धाय समुपस्थितम् दैवतेश्च समागम्य द्रष्टुमप्यागतो रणम् उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यमक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमना मयूर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पातिहवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्निः प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खगस्तिमान् सुवर्णसदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधी रुक्मजु सामपारगः घनवृष्टिरपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मान् नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये
विश्ववैभूतं तथैव सृजति प्रभुः जायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जाग्रत्ति भूतेषु परिनिष्ठतः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघवा पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्या तदागस्तो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्यातु परं हर्षमवाप्तनवान् त्रिराचम्य शुचित् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागम सर्वयत्नेन महतावधे तस्य द्रुतोऽभवत् अधरविवदनिरीक्ष्य रामं मुदितमानः परमं बृहृषमाणः निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरेति आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महासूरं ब्रह्म विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् बृंहितं तेजःपुञ्जं च वायुराकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धूकपुष्पसङ्कासं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगत्कर्तारं महा